अनुमत्यै पुरोडाशं पुरोडाशमनुमत्या अनुमत्यै पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशमनुमत्या अनुमत्यै पुरोडाशमष्टाकपालम् अनुमत्या इत्यनुमत्यै पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालं निर्णिरष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालन्निः अष्टाकपालं निर्णिरष्टाकपालमष्टाकपालं निर्भवति भवति निरष्टाकपालमष्टाकपालं निर्भवति अष्टाकपालमित्यष्टाकपालं निर्भवति भवति निर्निर्भवति धेनुर्धे निर्भवति निर्निर्भवति धेनुः भवति धेनुर्धे निर्भवति भवति धेनुर्दक्षिणा दक्षिणा धेनुर्भवति भवति धेनुर्दक्षिणा धेनुर्दक्षिणा दक्षिणा धेनुर्धेनुर्दक्षिणा ये दक्षिणा धेनुर्धेनुर्दक्षिणा ये दक्षिणा ये दक्षिणा दक्षिणा ये प्रत्यञ्चः प्रत्यञ्चो ये दक्षिणा दक्षिणा ये प्रत्यञ्चः प्रत्यञ्चो ये प्रत्यञ्चः शम्यायाः शम्यायाः प्रत्यञ्चो ये प्रत्यञ्चः शम्यायाः प्रत्यञ्चः शम्यायाः शम्यायाः प्रत्यञ्चः प्रत्यञ्चः शम्याया अवशीयन्ते वशीयन्ते शम्यायाः प्रत्यञ्चः शम्याया अवशीयन्ते शम्याया अवशीयन्ते वशीयन्ते शम्याया शम्याया अवशीयन्ते तन्दमवशीयन्ते शम्याया शम्याया अवशीयन्ते तम् अवशीयन्ते तन्दमवशीयन्ते वशीयन्ते तन्नैरृतन्नैरृतन्तमवशीयन्ते वशीयन्ते तन्नैरृतम् अवशीयन्त इत्यवशीयन्ते तन्नैरृतन्नैरृतं तन्नैरृतमेककपालमेककपालं नैरृतं तन्नैरृतमेककपालं नैरृतमेककपालमेककपालं नैरृतं नैरृतमेककपालं कृष्णं कृष्णमेककपालं नैरृतं नैरृतमेककपालं कृष्णं नैरृतमिति नैः ऋतम् एककपालं कृष्णं कृष्णमेककपालमेककपालं कृष्णं वासो वासः कृष्णमेककपालमेककपालं कृष्णं वासः एककपालमित्येककपालं कृष्णं वासो वासः कृष्णं कृष्णं वासः कृष्णतोषं कृष्णतोषं वासः कृष्णं कृष्णं वासः कृष्णतोषं वासः कृष्णतोषं कृष्णतोषं वासो वासः कृष्णतोषं दक्षिणा दक्षिणा कृष्णतोषं वासो वासः कृष्णतोषं दक्षिणा कृष्णतोषं दक्षिणा दक्षिणा कृष्णतोषं कृष्णतोषं दक्षिणा विविदक्षिणा कृष्णतोषं कृष्णतोषं दक्षिणा वि कृष्णतोषमिति कृष्णतोषं दक्षिणा विविदक्षिणा दक्षिणा विहिः विदक्षिणा दक्षिणा विहिः विविः स्वाहा स्वाहेहि विविः स्वाहा इह स्वाहा स्वाहेहि स्वाहाहुतिमाहुतिग् स्वाहेहि स्वाहाहुतिं स्वाहाहुतिमाहुतिग् स्वाहा स्वाहाहुतिञ्जुषाणो जुषाण आहुतिग् स्वाहा स्वाहाहुतिञ्जुषाणः आहुतिञ्जुषाणो जुषाण आहुतिमाहुतिञ्जुषाण एष जुषाण आहुतिमाहुतिञ्जुषाण एषः आहुतिमित्याहुतिं जुषाण एष जुषाणो जुषाण एष तेत एष जुषाणो जुषाण एष ते एष तेत एष ते निरुते निरुतेत एष ते निरुते ते निरुते निरुते ते निरुते भागो भागो निरुते ते निरुते भागः निरुते भागो भागो निरुते निरुते भागो भूते भूते भागो निरुते भागो भूते निरुत इति निरुते भागो भूते भूते भागो भागो भूते हविष्मती भूते भागो भागो भूते हविष्मती भूते भूते हविष्मत्यस्यसि हविष्मती भूते हविष्मत्यसि हविष्मत्यसि मुञ्चासि हविष्मत्यसि मुञ्चास्यसि मुञ्चेममिमं मुञ्चास्यसि मुञ्चेममिमं मुञ्चेमम गुंहसो गुंहस इमं मुञ्चेमम गुंहसः इमम गुंहसो गुंहस इममिमम गुंहस स्वाहा स्वाहा गुंहस इममिमम गुंहस स्वाहा अगुंहस स्वाहा स्वाहा गुंहसो गुंहस स्वाहा नमो नमः स्वाहा गुंहसो गुंहस स्वाहा नमः स्वाहा नमो नमः स्वाहा स्वाहा नमो यो नमः स्वाहा स्वाहा नमो यः नमो यो नमो य इदमिदं यो नमो य इदमिदं यो य इदं चकार चकारेदं यो य इदं चकार चकारेदमिदं चकारादित्यमादित्यं चकारेदमिदं चकारादित्यं
चकारादित्यमादित्यं चकार चकारादित्यं चरुं चरुमादित्यं चकार चकारादित्यं चरुम् आदित्यं चरुं चरुमादित्यमादित्यं चरुन्नरणिश्चरुमादित्यमादित्यं चरुन्निः चरुन्नरणिश्चरुं चरुन्निर्वपति वपति निश्चरुं चरुन्निर्वपति निर्वपति वपति निर्निर्वपति वरो वरो वपति निर्निर्वपति वरः वपति वरो वरो वपति वपति वरो दक्षिणा दक्षिणा वरो वपति वपति वरो दक्षिणा वरो दक्षिणा दक्षिणा वरो वरो दक्षिणाग्ना वैष्णवमा आज्ञा वैष्णवं दक्षिणा वरो वरो दक्षिणाग्ना वैष्णवं दक्षिणाग्ना वैष्णवमा आज्ञा वैष्णवं दक्षिणा दक्षिणाग्ना वैष्णवमेकादशकपालमेकादशकपालमाज्ञा वैष्णवं दक्षिणा दक्षिणाग्ना वैष्णवमेकादशकपालम् आज्ञा वैष्णवमेकादशकपालमेकादशकपालमाज्ञा वैष्णवमा आज्ञा वैष्णवमेकादशकपालं वामनो वामन एकादशकपालमाज्ञा वैष्णवमा आज्ञा वैष्णवमेकादशकपालं वामनः आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालं वामनो वामन एकादशकपालमेकादशकपालं वामनो वही वही वामन एकादशकपालमेकादशकपालं वामनो वही एकादशकपालमित्येकादशकपालं वामनो वही वही वामनो वामनो वही दक्षिणा दक्षिणा वही वामनो वामनो वही दक्षिणा दक्षिणा वही वही दक्षिणाग्निशोमीयमग्निशोमीयं दक्षिणा वही दक्षिणाग्निशोमीयं दक्षिणाग्निशोमीयमग्निशोमीयं दक्षिणा दक्षिणाग्निशोमीयमेकादशकपालमेकादशकपालमग्निशोमीयं दक्षिणा दक्षिणाग्निशोमीयमेकादशकपालम् अग्निशोमीयमेकादशकपालमेकादशकपालमग्निशोमीयमग्निशोमीयमेकादशकपालमो हिरण्यमग्निशोमीयमग्निशोमीयमेकादशकपालमो हिरण्यम् अग्निशोमीयमित्यग्निशोमीयम्